మూడవ రోజు నకులి శ్యామల దేవి రూపంలో అమ్మవారు మనకు దర్శనమిస్తారు. ఐం ఓం ష్టాపిధాన నకులి క్లీం దంతైః పరివృత్తాపవిః సౌః సర్వస్యై వాచై సానచారుమామిహావాదయేత్ వద వద వాగ్వాదిని స్వాహా. ఐం ఓం ష్టాపిధాన నకులి క్లీం దంతైః పరివృత్తాపవిః సౌః సర్వస్యై వాచై సానచారుమామిహావాదయేత్ వద వద వాగ్వాదిని స్వాహా. ఐం ఓం ష్టాపిధాన నకులి క్లీం దంతైః పరివృత్తాపవిః సౌః సర్వస్యై వాచై సానచారుమామిహావాదయేత్ వద వద వాగ్వాదిని స్వాహా. ఐం ఓం ష్టాపిధాన నకులి క్లీం దంతైః పరివృత్తాపవిః సౌః సర్వస్యై వాచై సానచారుమామిహావాదయేత్ వద వద వాగ్వాదిని స్వాహా. ఐం ఓం ష్టాపిధాన నకులి క్లీం దంతైః పరివృత్తాపవిః సౌః సర్వస్యై వాచై సానచారుమామిహావాదయేత్ వద వద వాగ్వాదిని స్వాహా. ఐం ఓం ష్టాపిధాన నకులి క్లీం దంతైః పరివృత్తాపవిః సౌః సర్వస్యై వాచై సానచారుమామిహావాదయేత్ వద వద వాగ్వాదిని స్వాహా. ఐం ఓం ష్టాపిధాన నకులి క్లీం దంతైః పరివృత్తాపవిః సౌః సర్వస్యై వాచై సానచారుమామిహావాదయేత్ వద వద వాగ్వాదిని స్వాహా. ఐం ఓం ష్టాపిధాన నకులి క్లీం దంతైః పరివృత్తాపవిః సౌః సర్వస్యై వాచై సానచారుమామిహావాదయేత్ వద వద వాగ్వాదిని స్వాహా. ఐం ఓం ష్టాపిధాన నకులి క్లీం దంతైః పరివృత్తాపవిః సౌః సర్వస్యై వాచై సానచారుమామిహావాదయేత్ వద వద వాగ్వాదిని స్వాహా. ఐం ఓం ష్టాపిధాన నకులి క్లీం దంతైః పరివృత్తాపవిః సౌః సర్వస్యై వాచై సానచారుమామిహావాదయేత్ వద వద వాగ్వాదిని స్వాహా. ఐం ఓం ష్టాపిధాన నకులి క్లీం దంతైః పరివృత్తాపవిః
सौः सर्वस्यै वाच ईशानचारुमामिहावादयेत् वद वद वाग्वादिनी स्वाहा ऐं ॐ श्रापिधाननकुली क्लीं दन्तैः परिवृत्ता पविः सौः सर्वस्यै वाच ईशानचारुमामिहावादयेत् वद वद वाग्वादिनी स्वाहा ऐं ॐ श्रापिधाननकुली क्लीं दन्तैः परिवृत्ता पविः सौः सर्वस्यै वाच ईशानचारुमामिहावादयेत् वद वद वाग्वादिनी स्वाहा ऐं ॐ श्रापिधाननकुली क्लीं दन्तैः परिवृत्ता पविः सौः सर्वस्यै वाच ईशानचारुमामिहावादयेत् वद वद वाग्वादिनी स्वाहा ऐं ॐ श्रापिधाननकुली क्लीं दन्तैः परिवृत्ता पविः सौः सर्वस्यै वाच ईशानचारुमामिहावादयेत् वद वद वाग्वादिनी स्वाहा ऐं ॐ श्रापिधाननकुली क्लीं दन्तैः परिवृत्ता पविः सौः सर्वस्यै वाच ईशानचारुमामिहावादयेत् वद वद वाग्वादिनी स्वाहा ऐं ॐ श्रापिधाननकुली क्लीं दन्तैः परिवृत्ता पविः सौः सर्वस्यै वाच ईशानचारुमामिहावादयेत् वद वद वाग्वादिनी स्वाहा ऐं ॐ श्रापिधाननकुली क्लीं दन्तैः परिवृत्ता पविः सौः सर्वस्यै वाच ईशानचारुमामिहावादयेत् वद वद वाग्वादिनी स्वाहा ऐं ॐ श्रापिधाननकुली क्लीं दन्तैः परिवृत्ता पविः सौः सर्वस्यै वाच ईशानचारुमामिहावादयेत् वद वद वाग्वादिनी स्वाहा ऐं ॐ श्रापिधाननकुली क्लीं दन्तैः परिवृत्ता पविः सौः सर्वस्यै वाच ईशानचारुमामिहावादयेत् वद वद वाग्वादिनी स्वाहा ऐं ॐ श्रापिधाननकुली क्लीं दन्तैः परिवृत्ता पविः सौः सर्वस्यै वाच ईशानचारुमामिहावादयेत् वद वद वाग्वादिनी स्वाहा ऐं ॐ श्रापिधाननकुली क्लीं दन्तैः परिवृत्ता
परिवृत्तापविः सौः सर्वस्यै वाचयी सानचारुमामिहावादयेत् वद वद वाग्वादिनी स्वाहा ऐं ॐ स्टापिधाननकुली क्लीं दन्तैः परिवृत्तापविः सौः सर्वस्यै वाचयी सानचारुमामिहावादयेत् वद वद वाग्वादिनी स्वाहा ऐं ॐ स्टापिधाननकुली क्लीं दन्तैः परिवृत्तापविः सौः सर्वस्यै वाचयी सानचारुमामिहावादयेत् वद वद वाग्वादिनी स्वाहा ऐं ॐ स्टापिधाननकुली क्लीं दन्तैः परिवृत्तापविः सौः सर्वस्यै वाचयी सानचारुमामिहावादयेत् वद वद वाग्वादिनी स्वाहा ऐं ॐ स्टापिधाननकुली क्लीं दन्तैः परिवृत्तापविः सौः सर्वस्यै वाचयी सानचारुमामिहावादयेत् वद वद वाग्वादिनी स्वाहा ऐं ॐ स्टापिधाननकुली क्लीं दन्तैः परिवृत्तापविः सौः सर्वस्यै वाचयी सानचारुमामिहावादयेत् वद वद वाग्वादिनी स्वाहा ऐं ॐ स्टापिधाननकुली क्लीं दन्तैः परिवृत्तापविः सौः सर्वस्यै वाचयी सानचारुमामिहावादयेत् वद वद वाग्वादिनी स्वाहा ऐं ॐ स्टापिधाननकुली क्लीं दन्तैः परिवृत्तापविः सौः सर्वस्यै वाचयी सानचारुमामिहावादयेत् वद वद वाग्वादिनी स्वाहा ऐं ॐ स्टापिधाननकुली क्लीं दन्तैः परिवृत्तापविः सौः सर्वस्यै वाचयी सानचारुमामिहावादयेत् वद वद वाग्वादिनी स्वाहा ऐं ॐ स्टापिधाननकुली क्लीं दन्तैः परिवृत्तापविः सौः सर्वस्यै वाचयी सानचारुमामिहावादयेत् वद वद वाग्वादिनी स्वाहा ऐं ॐ स्टापिधाननकुली क्लीं दन्तैः परिवृत्तापविः सौः सर्वस्यै वाचयी सानचारुमामिहावादयेत् वद वद वाग्वादिनी स्वाहा ऐं ॐ स्टापिधाननकुली
क्लीं दन्तैः परिवृत्ता पविः सौः सर्वस्यै वाचै सानचारुमामिहावादयेत् वद वद वाग्वादिनी स्वाहा ऐं ॐ स्टापिधाननकुली क्लीं दन्तैः परिवृत्ता पविः सौः सर्वस्यै वाचै सानचारुमामिहावादयेत् वद वद वाग्वादिनी स्वाहा ऐं ॐ स्टापिधाननकुली क्लीं दन्तैः परिवृत्ता पविः सौः सर्वस्यै वाचै सानचारुमामिहावादयेत् वद वद वाग्वादिनी स्वाहा ऐं ॐ स्टापिधाननकुली क्लीं दन्तैः परिवृत्ता पविः सौः सर्वस्यै वाचै सानचारुमामिहावादयेत् वद वद वाग्वादिनी स्वाहा ऐं ॐ स्टापिधाननकुली क्लीं दन्तैः परिवृत्ता पविः सौः सर्वस्यै वाचै सानचारुमामिहावादयेत् वद वद वाग्वादिनी स्वाहा ऐं ॐ स्टापिधाननकुली क्लीं दन्तैः परिवृत्ता पविः सौः सर्वस्यै वाचै सानचारुमामिहावादयेत् वद वद वाग्वादिनी स्वाहा ऐं ॐ स्टापिधाननकुली क्लीं दन्तैः परिवृत्ता पविः सौः सर्वस्यै वाचै सानचारुमामिहावादयेत् वद वद वाग्वादिनी स्वाहा ऐं ॐ स्टापिधाननकुली क्लीं दन्तैः परिवृत्ता पविः सौः सर्वस्यै वाचै सानचारुमामिहावादयेत् वद वद वाग्वादिनी स्वाहा ऐं ॐ स्टापिधाननकुली क्लीं दन्तैः परिवृत्ता पविः सौः सर्वस्यै वाचै सानचारुमामिहावादयेत् वद वद वाग्वादिनी स्वाहा ऐं ॐ स्टापिधाननकुली क्लीं दन्तैः परिवृत्ता पविः सौः सर्वस्यै वाचै सानचारुमामिहावादयेत् वद वद वाग्वादिनी स्वाहा ऐं ॐ स्टापिधाननकुली क्लीं दन्तैः परिवृत्ता पविः सौः सर्वस्यै वाचै सानचारुमामिहावादयेत् वद वद वाग्वादिनी स्वाहा ऐं
ॐ स्टापिधाननकुली क्लीं दन्तैः परिवृत्ता पविः सौः सर्वस्यै वाचै सानचारुमामिहावादयेत् वद वद वाग्वादिनी स्वाहा ऐं ॐ स्टापिधाननकुली क्लीं दन्तैः परिवृत्ता पविः सौः सर्वस्यै वाचै सानचारुमामिहावादयेत् वद वद वाग्वादिनी स्वाहा ऐं ॐ स्टापिधाननकुली क्लीं दन्तैः परिवृत्ता पविः सौः सर्वस्यै वाचै सानचारुमामिहावादयेत् वद वद वाग्वादिनी स्वाहा ऐं ॐ स्टापिधाननकुली क्लीं दन्तैः परिवृत्ता पविः सौः सर्वस्यै वाचै सानचारुमामिहावादयेत् वद वद वाग्वादिनी स्वाहा ऐं ॐ स्टापिधाननकुली क्लीं दन्तैः परिवृत्ता पविः सौः सर्वस्यै वाचै सानचारुमामिहावादयेत् वद वद वाग्वादिनी स्वाहा ऐं ॐ स्टापिधाननकुली क्लीं दन्तैः परिवृत्ता पविः सौः सर्वस्यै वाचै सानचारुमामिहावादयेत् वद वद वाग्वादिनी स्वाहा ऐं ॐ स्टापिधाननकुली क्लीं दन्तैः परिवृत्ता पविः सौः सर्वस्यै वाचै सानचारुमामिहावादयेत् वद वद वाग्वादिनी स्वाहा ऐं ॐ स्टापिधाननकुली क्लीं दन्तैः परिवृत्ता पविः सौः सर्वस्यै वाचै सानचारुमामिहावादयेत् वद वद वाग्वादिनी स्वाहा ऐं ॐ स्टापिधाननकुली क्लीं दन्तैः परिवृत्ता पविः सौः सर्वस्यै वाचै सानचारुमामिहावादयेत् वद वद वाग्वादिनी स्वाहा ऐं ॐ स्टापिधाननकुली क्लीं दन्तैः परिवृत्ता पविः सौः सर्वस्यै वाचै सानचारुमामिहावादयेत् वद वद वाग्वादिनी स्वाहा ऐं ॐ स्टापिधाननकुली क्लीं दन्तैः परिवृत्ता पविः सौः सर्वस्यै वाचै सानचारुमामिहावादयेत् वद वद वाग्वादिनी स्वाहा
ऐं ॐ स्टापिधाननकुली क्लीं दन्तैः परिवृत्ता पविः सौः सर्वस्यै वाचै सानचारुमामिहावादयेत् वद वद वाग्वादिनी स्वाहा ऐं ॐ स्टापिधाननकुली क्लीं दन्तैः परिवृत्ता पविः सौः सर्वस्यै वाचै सानचारुमामिहावादयेत् वद वद वाग्वादिनी स्वाहा ऐं ॐ स्टापिधाननकुली क्लीं दन्तैः परिवृत्ता पविः सौः सर्वस्यै वाचै सानचारुमामिहावादयेत् वद वद वाग्वादिनी स्वाहा ऐं ॐ स्टापिधाननकुली क्लीं दन्तैः परिवृत्ता पविः सौः सर्वस्यै वाचै सानचारुमामिहावादयेत् वद वद वाग्वादिनी स्वाहा ऐं ॐ स्टापिधाननकुली क्लीं दन्तैः परिवृत्ता पविः सौः सर्वस्यै वाचै सानचारुमामिहावादयेत् वद वद वाग्वादिनी स्वाहा ऐं ॐ स्टापिधाननकुली क्लीं दन्तैः परिवृत्ता पविः सौः सर्वस्यै वाचै सानचारुमामिहावादयेत् वद वद वाग्वादिनी स्वाहा